संस्कृताय नमो नमः। मम नाम रेणु झा, अंशकालिक सहायक प्राचार्य, नागा अर्जुन उमेश संस्कृत महाविद्यालय तरोनी दरभंगा अंतर्गत। अहं तत्रैव साहित्यविषये शिक्षकोऽस्मि। अद्य शास्त्रे प्रथमखण्डस्य छात्रान् शीर्षकः साहित्यदर्पणस्य कर्तुः समयस्य नाम निर्दिश्यताम्। अर्थात साहित्यदर्पणस्य कर्तॄणां समयस्य निर्दिश्यताम्। संक्षेपेण यदा उत्तरं के ओर अहं प्रवेशं करोमि। वन्दामहे महेशान् चण्डको दण्डखण्डनं जानकी हृदयानन्दचन्दनं रघुनन्दनं नमो नमः। साहित्यदर्पणस्य कर्तारः कविराज श्री विश्वनाथ महापात्रा आसन् इति साहित्यदर्पणग्रन्थस्य समाप्तिसूचकान्तिमश्लोकेन ज्ञायते। एतेनैव चास्य पितुः चन्द्रशेखर कविराजेति नाम च ज्ञायते। श्री चन्द्रशेखर कविराजोऽपि साहित्यशास्त्रस्य ज्ञाता आसीत्। साहित्यदर्पण एव इत्यस्मात् पादानामित्यादीनां बहूनां श्लोकानाम् उद्धरणदानात् ज्ञायते। साहित्यदर्पण ग्रन्थनिर्माणे केवलं मम्मटस्य खण्डनमेव नासीत् प्रयोजनं, किन्तु एकस्मिन्नेव ग्रन्थे रसरूपकस्य रसमञ्जर्याश्च सङ्ग्रहः येन स्यात् इत्यपि। एवं च काव्यशास्त्रे अयमेक एव ग्रन्थः यथा सर्वामावश्यकतां पूरयेदित्यादिकं विषयं मनसि निधाय एव अयमासीत् प्रयत्न इति मन्ये। श्री विश्वनाथ कविराजस्य समये विषये तु प्रायः विवादो नास्त्येव, यतः साहित्यदर्पणस्य चतुर्थे परिच्छेदे अस्फुटव्यङ्ग्यस्योपदाहरणे सन्धोत्सर्गस्वहरणं विग्रहे प्राणनिग्रहः अल्लावुद्दीन नृपतौ च सन्धिर् न च विग्रहः इति श्लोके अलावुद्दीन मसऊद इति नाम्ना प्रसिद्धो यवनराजः 1316 ख्रीष्टाब्दे दिल्लीश्वर एव आसीत्, यस्य विषप्रयोगेन मारितो अभवत्। एतेन विश्वनाथस्य समयस्त्रयोदश शतकस्यान्तिमः कालः निर्णीयते। 1384 ख्रीष्टाब्दे लिखितस्य साहित्यदर्पणस्योपलब्ध्या च त्रयोदश शतकस्योत्तरार्धे निश्चीयते। यथा साहित्यदर्पण श्री विश्वनाथ कविराजानां नाम सन्धिग्रहीक महापात्रेति पदघटितमेव दृश्यते। तेनानुमीयते यत् कस्यापि राज्ये अयं मात्य आसीत्। श्री विश्वनाथ कविराजस्य पूर्वपुरुषाणाम् उत्कलप्रान्तीय कलिङ्गराज्य सम्बन्धस्य सत्त्वात् तत्रैवायं सम्बद्धः आसीदिति च मन्यते। अल्वेट् वेवर महाशयस्तु लिखित ख्रीष्टाब्दीय 15 शतके पूर्वाङ्गे ब्रह्मपुत्रतटे साहित्यदर्पणो विरचिति। जगन्मोहन शर्मा कृतचण्ड कौशिक नाटक भूमिका लिखन्ति। तच्च 1384 ख्रीष्टाब्दीय हस्तलिखित ग्रन्थावगमनेनैव खण्डितं भवति। अतः साहित्यदर्पणस्य कर्ता श्री विश्वनाथः त्रयोदश शतकस्योत्तरार्धे उत्कलदेशे आसीदिति सिद्धयति। नमो नमः।